नमस्ते प्रियप्रेक्षकाः। अत्र ज्योतिषशास्त्रे त्रिग्रहयोगविषयः एव अहमत्र चर्चां करोमि। अत्र चर्चाविषये त्रिग्रहयोगाः के भवन्ति? अत्र अङ्गारकः, कुजः, बुधः, सौम्यः, गुरुः, सुरगुरुः, देवाचार्यश्च भवन्ति। अत्र येषां त्रिग्रहयोगाद् जातः नरः कीदृशः भवति इत्येव आचार्यः अत्र विवृणोति। सुगविक्षोणीनादः सद्युवतिपतिः परार्थ उद्युक्तः गान्धर्ववेदकुशलः सुरगुरुबुध भूसुदे सहितः। अत्र ग्रन्थकारः कल्याणवर्मा भवति। अस्य महद्ग्रन्थश्च भवति सारावली। अत्र सारावल्यां येषां त्रिग्रहाणां योगः ईदृशरीत्या सः विशदीकरोति। योगेऽस्मिन् जातः नरः सुकविः भवति। शोभनः कविः सुकविः। सः कविश्रेष्ठः भवति। अत्र बुद्धिपतिः गुरुः, बुद्धिकारकः बुधः। अनयोः संयोगात् गीतप्रियो नृत्तवित् इति दिग्ग्रहयोगे पूर्वं वयं पठितवन्तः। अत्र कुजस्य संयोगे त्रिग्रहयोगः आगच्छति। अस्मिन् योगे जात नरः शोभन, सः कविश्रेष्ठः भवति। पुनः सः क्षोणीनादः भवति। सः क्षोण्यः नादः भवति। सः भूपालः भवति। सः भुवं पालयति। राष्ट्रनिर्माणप्रवर्तने अङ्गारकस्य सान्निध्यं महत् एव वर्तते। सौम्यग्रहाभ्यां सः अङ्गारकस्य योगे सः नेतृत्वगुणे आरोहति। राजतुल्यरीत्या सः समाजे विलसति इत्यर्थः। पुनः सः नरः सद्युवतिपतिश्च भवति। सत्याः युवती भवति सद्युवती। अत्र सत्याः युवत्याः पतिः भर्ता इति रूपेण सः प्रशोभते। अस्य भार्या साध्वी भवति, पतिव्रता भवति। सः पतिव्रतायाः पतिः भवति। सः गुणवत्याः वनितायाः पुमान् भवति इत्यर्थः। सः परार्थे उद्युक्तः भवति, अन्यकार्यनिरतः भवति। अन्येषां साहाय्यमाचरितुम् अथवा समाजे वा साहाय्यरूपेण अस्य साहाय्यमाचरितुं सः सर्वदा सन्नद्धः भवति इत्यर्थः। पुनः गन्धर्ववेदकुशलः भवति। गान्धर्ववेदः कः भवति? सङ्गीतं। गान्धर्ववेदं किं भवति? सङ्गीतं भवति। सः सङ्गीतविषये सः कुशलः अग्रगण्यः भवति। अत्र दिग्ग्रहयोगे बुध गुरु संयोगे फलविवरणं होराचार्यः इत्थं ददाति। सौम्ये रङ्गजरे बृहस्पतियुते गीतप्रियो नृत्तवित्। अत्र बुध गुरोः योगे गीतप्रियः, अस्य गीतविषयेषु गानविषयेषु प्रियत्वमस्ति। नृत्तवित्, सः नृत्तं जानाति च। अत्र मङ्गलस्य संयोगे सः सङ्गीतविषये विशेषेण अस्य सः तत्परः भवति। अस्य ज्ञानं च जनस्य अस्य लभते च इत्यर्थः। सुयोगः भवति अत्र त्रिग्रहयोगः। धन्यवादः।